ॐ नमो भगवते वासुदेवाय। ब्राह्मण उवाच परिग्रहो हि दुःखाय यद्यत्प्रियतमं नृणाम् अनन्तं सुखमाप्नोति तद्विद्वान्यस्त्वकिञ्चनः। सामिषङ्कुररञ्जघ्नुर्बलिनो ये निरामिषाः तदामिषं परित्यज्य ससुखं समविन्दत। न मे मानावमानौ स्तो न चिन्ता गेहपुत्रिणाम्। आत्मक्रीड आत्मरतिर्विचरामीह बालवत्। द्वावेव चिन्तया मुक्तौ परमानन्दाप्लुतौ। यो विमुग्धो जडो बालो यो गुणेभ्यः परङ्गतः। क्वचित् कुमारी त्वात्मानं वृणानान् गृहमागतान् स्वयन्तान् अर्हयामास क्वापि यातेषु बन्धुषु। तेषामभ्यवहारार्थं शालीन् रहसि पार्थिव अवघ्नन्त्या प्रकोष्ठस्थाश्चक्रुशङ्खास्वनं महत्। सा तज्जुगुप्सितं मत्वा महती व्रीडिता ततः। बभञ्जैकैकशङ्खान् द्वौ द्वौ पाण्योरशेषयत्। उभयोरप्यभूद्घोषो ह्यवघ्नन्त्या स्म शङ्खयोः। तत्राप्येकन्निरभिददेकस्मान्नाभवध्वनिः। अन्वशिक्षमिमं तस्या उपदेशमरिन्दम। लोकाननुचरन्नेतान् लोकतत्त्वविवित्सया। वासे बहूनां कलहो भवेद्वार्ताद्वयोरपि। एक एव चरेत्तस्मात् कुमार्या इव कङ्कणः। मन एकत्र संयुज्याज्जितश्वासो जितासनः। वैराग्याभ्यासयोगेन ध्रियमाणमतन्द्रितः। यस्मिन्मनो लब्धपदं यतेतच्छनैः शनैर्मुञ्चति कर्मरेणोन्। सत्त्वेन वृद्धेन रजस्तमश्च विधूय निर्वाणमुपैत्यनिन्धनम्। तदैवमात्मन्यवरुद्धचित्तो न वेद किञ्चिद्बहिरन्तरं वा। यथेषुकारो नृपतिं व्रजन्तमिषौ गतात्मा न ददर्श पार्श्वे। एकचार्यनिकेतस्यादप्रमत्तो गुहाशयः। अलक्ष्यमाण आचारैर्मुनिरेकोऽल्पभाषणः। गृहारम्भोति दुःखाय विफलश्चाध्रुवात्मनः। सर्पः परकृतं वेश्म प्रविश्य सुखमेधते। एको नारायणो देवः पूर्वसृष्टं स्वमायया। संहृत्य कालकलया कल्पान्त इदमीश्वरः। एक एवाद्वितीयो भूदात्माधारोऽखिलाश्रयः। कालेनात्मानुभावेन साम्यन्नीतासु शक्तिषु। सत्त्वादिष्वादिपुरुषः प्रधानपुरुषेश्वरः। परावराणां परम आस्ते कैवल्यसंज्ञितः। केवलात्मानुभावेन स्वमायां त्रिगुणात्मिका। संक्षोभयन् सृजत्यादौ तया सूत्रमरिन्दम। तामाहुस्त्रिगुणव्यक्तिं सृजन्तीं विश्वतोमुखम्। यस्मिन् प्रोतमिदं विश्वं येन संसरते पुमान्। यथोर्ननाभिर्हृदयादूर्नां सन्तत्यवक्त्रतः। तया विहृत्य भूयस्ताङ्ग्रसत्येवं महेश्वरः। यत्र यत्र मनोदेही धारयेत् सकलं धिया। स्नेहाद्वेषाद्भयाद्वापि याति तत्तत्सरूपताम्। कीटः पेशस्कृतं ध्यायन् कुड्यान्तेन प्रवेशितः। याति तत्सात्मतां राजन् पूर्वरूपमसन्त्यजन्। एवं गुरुभ्य एतेभ्य एषा मे शिक्षिता मतिः। स्वात्मोपशिक्षितां बुद्धिं शृणु मे वदतः प्रभो। देहो गुरुर्मम विरक्तिविवेकहेतुर्बिभ्रत्स्म सत्त्वनिधनं सततार्त्युदर्कम्। तत्त्वान्यनेन विमृशामि यथा तथापि पारक्यमित्यवसितो विचराम्यसङ्गः। जायात्मजार्थपशुभृत्यगृहाप्तवर्गान् पुष्णाति यत्प्रियचिकीर्षतया वितन्वन्।
स्वान्ते सकृच्छ्रमवरुद्धधनः स देहः सृष्ट्वास्य बीजमवसीदति वृक्षधर्मा जिह्वैकतो मुमपकर्षति कर्हितर्षाशिष्णोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च फलदृक्वच कर्मशक्तिर्बह्व्यः सपत्न्य इव गेहपतिं लुनन्ते सृष्ट्वा पुराणि विविधान्यजयात्मशक्त्या वृक्षान् सरीसृपपशून् खगदंशमत्स्यान् तैस्तैरतुष्टहृदयः पुरुषं विधाय ब्रह्मावलोकधिषणं मुदमापदेवः लब्ध्वा सुदुर्लभमिदं बहुसम्भवान्ते मानुष्यमर्थदमनित्यमपीह धीरः तूर्णय्यतेत न पतेदनु मृत्युयावन्निःश्रेयसाय विषयः खलु सर्वतः स्यात् एवं सञ्जातवैराग्यो विज्ञानालोक आत्मनि विचरामि महीमेतां मुक्तसङ्गो नहं कृतिः न ह्येकस्माद्गुरोर्ज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्मैतदद्वितीयं वै गीयते बहुधर्षिभिः श्रीभगवानुवाच इत्युक्त्वा स यदुं विप्रस्तमामन्त्यगभीरधीः वन्दितोऽभ्यर्थितो राज्ञा ययौ प्रीतो यथागतम् अवधूतवचः श्रुत्वा पूर्वेषान्नः स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 9मोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।